पाठ 12 संख्या। संख्यावाचिनः शब्दाः पुल्लिंग, स्त्रीलिंग, नपुंसकलिंग। एक, एकः वृक्षः, एका लता, एकं पुष्पम्। द्वि, द्वौ छात्रौ, द्वे अध्यापिके, द्वे नेत्रे। त्रि, त्रयः बालाः, तिस्रः कन्याः, त्रीणि क्रीडनकानि। चतुः अथवा चतुर्, चत्वारः अश्वाः, चतस्रः कलिकाः, चत्वारि कार्यानानि। 1 से 4 तक की संख्याओं में लिंग भेद होता है। 5 से आगे की संख्याएं तीनों लिंगों में समान होती हैं। पंच, पंच कपोताः, पंच चटकाः, पंच पत्राणि। षट्, षड्, षट् पादपाः, षट् नराः, षट् पुस्तकानि। सप्त, सप्त खगाः, सप्त मक्षिकाः, सप्त नक्षत्राणि। अष्ट, अष्ट मीनाः, अष्ट घटाः, अष्ट फलानि। नव, नव मूषिकाः, नव कोकिलाः, नव कन्दुकानि। दश, दश वृक्षाः, दश मालाः, दश कमलानि। संख्याएं विशेषण के रूप में प्रयुक्त होती हैं, अतः जो संज्ञा का लिंग, वचन, विभक्ति होगी उसी के अनुसार संख्यावाची शब्दों या विशेषणों का प्रयोग होगा। पुल्लिंग बहुवचन प्रथमा विभक्ति के कर्ता के साथ संख्या का रूप भी उसी के अनुसार होगा। अतः ध्यान दें, 1 से चतुः शब्द तक रूप तीनों लिंगों में अलग अलग होते हैं। एक शब्द का रूप केवल एक वचन में चलता है, द्विशब्द का द्विवचन में, त्रि और चतुः शब्द का रूप केवल बहुवचन में चलेगा। 1. विभक्ति पुल्लिंग, स्त्रीलिंग, नपुंसकलिंग। प्रथमा एकः बालः, एका कन्या, एकं पुष्पम्। द्वितीया एकं बालम्, एकां कन्याम्, एकं पुष्पम्। तृतीया एकेन बालेन, एकया कन्यया, एकेन पुष्पेण। चतुर्थी एकस्मै बालाय, एकस्यै कन्यायै, एकस्मै पुष्पाय। पंचमी एकस्मात् बालात्, एकस्याः कन्यायाः, एकस्मात् पुष्पात्। षष्ठी एकस्य बालस्य, एकस्याः कन्यायाः, एकस्य पुष्पस्य। सप्तमी एकस्मिन् बाले, एकस्यां कन्यायाम्, एकस्मिन् पुष्पे। द्वि विभक्ति पुल्लिंग, स्त्रीलिंग, नपुंसकलिंग। प्रथमा द्वौ अश्वौ, द्वे कलिके, द्वे पत्रे। द्वितीया द्वौ अश्वौ, द्वे कलिके, द्वे पत्रे। तृतीया द्वाभ्याम् अश्वाभ्याम्, द्वाभ्याम् कलिकाभ्याम्, द्वाभ्याम् पत्राभ्याम्। चतुर्थी द्वाभ्याम् अश्वाभ्याम्, द्वाभ्याम् कलिकाभ्याम्, द्वाभ्याम् पत्राभ्याम्। पंचमी द्वाभ्याम् अश्वाभ्याम्, द्वाभ्याम् कलिकाभ्याम्, द्वाभ्याम् पत्राभ्याम्। षष्ठी द्वयोः अश्वयोः, द्वयोः कलिकयोः, द्वयोः पत्रयोः। सप्तमी द्वयोः अश्वयोः, द्वयोः कलिकयोः, द्वयोः पत्रयोः। त्रि विभक्ति पुल्लिंग, स्त्रीलिंग, नपुंसकलिंग। प्रथमा त्रयः छात्राः, तिस्रः सारिकाः, त्रीणि फलानि। द्वितीया त्रीन् छात्रान्, तिस्रः सारिकाः, त्रीणि फलानि। तृतीया त्रिभिः छात्रैः, तिसृभिः सारिकाभिः, त्रिभिः फलैः। चतुर्थी त्रिभ्यः छात्रेभ्यः, तिसृभ्यः सारिकाभ्यः, त्रिभ्यः फलेभ्यः। पंचमी त्रिभ्यः छात्रेभ्यः, तिसृभ्यः सारिकाभ्यः, त्रिभ्यः फलेभ्यः। षष्ठी त्रयाणां छात्राणां, तिसॄणां सारिकानां, त्रयाणां फलानां। सप्तमी त्रिषु छात्रेषु, तिसृषु सारिकासु, त्रिषु फलेषु। चतुः अथवा चतुर् विभक्ति पुल्लिंग, स्त्रीलिंग, नपुंसकलिंग। प्रथमा चत्वारः देवाः,
चतस्रः लताः, चत्वारि पुस्तकानि। द्वितीया, चतुरः देवान्, चतस्रः लताः, चत्वारि पुस्तकानि। तृतीया, चतुर्भिः देवैः, चतस्रिभिः लताभिः, चतुर्भिः पुस्तकैः। चतुर्थी, चतुर्भ्यः देवेभ्यः, चतस्रिभ्यः लताभ्यः, चतुर्भ्यः पुस्तकेभ्यः। पंचमी, चतुर्भ्यः देवेभ्यः, चतस्रिभ्यः लताभ्यः, चतुर्भ्यः पुस्तकेभ्यः। षष्ठी, चतुर्णां देवानां, चतस्रिणां लतानां, चतुर्णां पुस्तकानां। सप्तमी, चतुर्षु देवेषु, चतस्रिषु लतासु, चतुर्षु पुस्तकेषु। पंच से आगे के रूप तीनों लिंगों में समान, पुल्लिंग बहुवचन के समान होते हैं। विभक्ति ही पंच, षट, सप्त, अष्ट, नव, दश। प्रथमा, पंच, षट, सप्त, अष्ट अथवा अष्टौ, नव, दश। द्वितीया, पंच, षट, सप्त, अष्ट अथवा अष्टौ, नव, दश। तृतीया, पंचभिः, षड्भिः, सप्तभिः, अष्टभिः, नवभिः, दशभिः। चतुर्थी, पंचभ्यः, षड्भ्यः, सप्तभ्यः, अष्टभ्यः अथवा अष्टाभ्यः, नवभ्यः, दशभ्यः। पंचमी, पंचभ्यः, षड्भ्यः, सप्तभ्यः, अष्टभ्यः अथवा अष्टाभ्यः, नवभ्यः, दशभ्यः। षष्ठी, पंचानां, षण्णां, सप्तानां, अष्टानां, नवानां, दशानां। सप्तमी, पंचसु, षड्सु, सप्तसु, अष्टसु अथवा अष्टासु, नवसु, दशसु। इन सभी संख्याओं का स्त्रीलिंग, पुल्लिंग, नपुंसक लिंग के साथ प्रयोग होता है। जैसे पुल्लिंग, स्त्रीलिंग, नपुंसक लिंग। पंच बालकाः, पंच बालिकाः, पंच फलानि। पंच बालान्, पंच बालिकाः, पंच फलानि। पंचभिः बालैः, पंचभिः बालिकाभिः, पंचभिः फलैः। पंचभ्यः बालेभ्यः, पंचभ्यः बालिकाभ्यः, पंचभ्यः फलेभ्यः। पंचभ्यः बालेभ्यः, पंचभ्यः बालिकाभ्यः, पंचभ्यः फलेभ्यः। पंचानां बालानां, पंचानां बालिकानां, पंचानां फलानां। पंचसु बालेषु, पंचसु बालिकासु, पंचसु फलेषु। इसी प्रकार षट, सप्त, अष्ट, नव, दश के भी रूपों का प्रयोग होगा। एकतः शत पर्यन्तं संख्यावाचक शब्दाः। एकः, एका, एकम्। द्वौ, द्वे, द्वे। त्रयः, तिस्रः, त्रीणि। चत्वारः, चतस्रः, चत्वारि। पंच, षड्, षट्। सप्त, अष्ट, नव, दश, एकादश, द्वादश, त्रयोदश, चतुर्दश, पंचदश, षोडश, सप्तदश, अष्टादश, नवदश, विंशतिः। एकविंशतिः, द्वाविंशतिः, त्रयोविंशतिः, चतुर्विंशतिः। पंचविंशतिः, षड्विंशतिः, सप्तविंशतिः, अष्टाविंशतिः। नवविंशतिः, त्रिंशत्, एकत्रिंशत्, द्वात्रिंशत्, त्रयस्त्रिंशत्, चतुस्त्रिंशत्, पञ्चत्रिंशत्, षट्त्रिंशत्, सप्तत्रिंशत्, अष्टात्रिंशत्, नवत्रिंशत्, चत्वारिंशत्। एकचत्वारिंशत्, द्विचत्वारिंशत्, त्रिचत्वारिंशत्, चतुश्चत्वारिंशत्, पञ्चचत्वारिंशत्, षट्चत्वारिंशत्, सप्तचत्वारिंशत्, अष्टचत्वारिंशत्, नवचत्वारिंशत्, पञ्चाशत्, एकपञ्चाशत्, द्विपञ्चाशत्, त्रिपञ्चाशत्, चतुःपञ्चाशत्, पञ्चपञ्चाशत्, षड्पञ्चाशत्, सप्तपञ्चाशत्, अष्टपञ्चाशत्, नवपञ्चाशत्, षष्टिः। एकषष्टिः, द्विषष्टिः, त्रिषष्टिः, चतुःषष्टिः, पञ्चषष्टिः, षट्षष्टिः, सप्तषष्टिः, अष्टषष्टिः, नवषष्टिः, सप्ततिः। एकसप्ततिः, द्विसप्ततिः, त्रिसप्ततिः, चतुःसप्ततिः, पञ्चसप्ततिः, षट्सप्ततिः, सप्तसप्ततिः,
अष्टसप्ततिः नवसप्ततिः अशीतिः एकाशीतिः द्वयशीतिः त्रयशीतिः चतुर्शीतिः पञ्चाशीतिः षड्शीतिः सप्ताशीतिः अष्टाशीतिः नवाशीतिः नवतिः एकनवतिः द्विनवतिः त्रिनवतिः चतुर्नवतिः पञ्चनवतिः षण्णवतिः सप्तनवतिः अष्टनवतिः नवनवतिः शतम् 1000 हजार सहस्रम 5000 5000 पंचसहस्रम 1 लाख लाख लक्षम 1 करोड़ करोड़ कोटिः